रामे मनोरवम् सहस्रनामदात्तुल्यम् रामनाम्बरानमे। ॐ राम रामेति रमीति रमे रामे मनोरवम् सहस्रनामदात्तुल्यम् रामनाम्बरानमे। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वादिसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। या देवी सर्वभूतेषु मातरूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जागृतिरूपेणि संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति सभ्यता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेणि संस्थिता नमस्तस्यै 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 नमो नमः।